इदानीं दृश्यते प्रायः असहितः अच् आच् काकपार्थिवादित्वात् समासः अत्र उच्यते। अनन्तरम् आच्च हल्च आज्झलौ न आज्झलौ नाज्झलौ इति, नाम आज्झलौ मिथः सवर्णौ नस्तः इत्यर्थः अत्र सम्पद्यते। तत्र आज्झलौ इत्यत्र विशेषः अयम् इत्युक्ते अस्माभिः यः तत्र उक्तमासीत् बाह्ययत्नाः यद्यपि सवर्णसंज्ञायाम् अनुपयुक्ताः तथापि अन्तरतम्यपरीक्षायाम् उपयोक्ष्यन्ते इति हेतोः अत्र हकारस्य स्थाने झकारः भवति। चवर्गः यः वर्तते तद्वर्गीयः हकारस्य झकारः सवर्णः भवति। अत्र पूर्वसवर्णः जयोः अन्यत्र स्यामिति तस्य अत्र एकं फलमपि उदाहरणमपि प्राप्तम् अस्माकं कृते। इदानीमपि दृष्टं वा न दृष्टं वा? न दृश्यते। स्क्रीन् न दृश्यते महोदय। स्क्रीन् न दृश्यते वा? इदानीं मया परन्तु अंशः तु अवगतम्। अंशः अवगतः किल? अवगतम्। कापि समस्या अस्ति, न ज्ञायते कुतः एतत्। तर्हि एवं करोमि, अनुवर्तयामि, यतोहि क्लेशः भवति। श्वः दर्शयन्तु महोदय। श्रवणेन श्वः नो चेत् दर्शयन्तु, अद्य नेट् सम्यक् नास्ति। तत्र महोदय आम् पुनः उक्त्वा एकवारं पुनः वदतु। कस्मिन् विषये? नाम कस्मिन् विषये? नाज्झलौ इत्यस्य नाज्झलौ इत्यस्य आकारसहितः अच् आच् नाम आसहितः अच् आच् सच हल्च नाम आच्च हल्च आज्झलौ द्वन्द्वसमासः न आज्झलौ नाज्झलौ इति। आम् महोदय, विषयः अवगतः इति मन्ये। तो यत्र तत्र मया यत्नः कृतश्चेदपि कुतश्चित् एवमेव समस्या दृश्यते, किमिति न ज्ञायते। आम् आम्, अस्तु, चिन्ता नास्ति। एवञ्च इदानीं किं जातं तर्हि आज्झलौ इत्यत्र विग्रहः अस्माभिः दृष्टः। आकारस्य तत्र प्रश्लेषः वर्तते। तर्हि तेन किं जातं नाम निषेधः विहितः इति हेतोः निषेधकरणेन फलं किम्? एवं नाम निषेधः उच्यते, सावर्ण्यं प्राप्तं, सावर्णे प्राप्ते निषेधोऽपि उक्तः, उक्ते निषेधे तस्य फलं प्रदर्शनीयं किल इत्युक्ते तत्र लिखति तेन तेन इत्युक्ते सावर्ण्यनिषेधेन दधि इत्यस्य हरति शीतलं षष्ठं सान्द्रम् इत्येतेषु परेषु यणादिकं न भवति इति। तत्र दधि इत्यस्य इदानीं दधि इति शब्दः वर्तते, ततः परत्वेन हरति इति शब्दः अस्ति इति मन्यताम्। तर्हि दधि हरति इत्यत्र किं भवति? दधि इत्यत्र यः इकारः अस्ति तस्य हकारे षकारे नाम षष्ठम् इति शब्दः प्रयुज्यते चेत् अनन्तरं सकारः शीतलं षष्ठं सान्द्रम् इति। तर्हि एतेषु हकार षकार सकार इत्यादिषु वर्णेषु परेषु यणादिकं न भवति इत्युक्तम्। कुतः? अयं यः हकारः वर्तते तस्य सावर्ण्यं केन प्राप्नोति स्म? अकारेण, एवं किल? प्राप्नोति इति। तर्हि अकारेण प्राप्नोति इत्युक्ते अकारः भवति अच्, असवर्णः अच्। तर्हि इको यणचि इति सूत्रेण तत्र यणादेशः स्यात्। अनन्तरं दधि शीतलं, तत्र पुस्तके केवलं साक्षात् एवं लिखितं दधि हरति, दधि इत्यस्य हरति शीतलं षष्ठं सान्द्रम् इत्युक्ते दधि इत्यस्य नाम इत्येतस्मात् परत्वेन यदा हरति इति भवति यणादेशः प्राप्नोति। शीतलम् इति अस्ति चेत् शीतलम् इति षकारः इचुयेषाणां तालु इति तालुस्थानसाम्यं तस्य वर्तते इति कारणात् इकारत्वेन तस्य ग्रहणं स्यात्। तर्हि दधि इ, अत्रापि इकारः अस्ति दधि इत्यत्र धकारोत्तरवर्ती, पुनश्च इकारः षकारः इकारत्वेन गृह्यते इति हेतोः तत्र सवर्णदीर्घः। अनन्तरं षष्ठम् इत्यत्र पुनः यणादेशः, यतोहि षकारः ऋटुरषाणां मूर्धः इति मूर्धस्थानिकः भवति इति असवर्णः अच् भवति, पुनः तत्र
यणादेशः अनन्तरं सान्द्रम् इत्यत्रापि यणादेशः इति एतादृशरीत्या याः आपत्तयः आसन् तासां निवारणं भवति। नाम एतेषु स्थलेषु दोषः स्यात् यदि अकार हकारयोः इकार शकारयोः ऋकार शकारयोः लकार सकारयोश्च परस्परं सावर्ण्यं स्यात् तुल्यास्य प्रयत्नम् इति सूत्रेण अनन्तरं नाज्जलौ इत्यनेन यदि निषेधः नोच्यते चेत् एतेषु स्थलेषु दोषः भवति। तर्हि एतेषु स्थलेषु दोषः भवति इति हेतोः नाज्जलौ इति सूत्रम् आरब्धम्। एवम् इति आगतं। तर्हि अन्यथा किं स्यात्? किमर्थं तथा आपादितं सवर्णसंज्ञा इत्युक्ते कथं ग्रहणं भवति? नाम शकारः अस्ति चेत् इकारत्वेन गृह्यते, शकारः अस्ति चेत् ऋकारत्वेन गृह्यते इति हकारः अस्ति चेत् अकारत्वेन गृह्यते। कथं तेषां ग्रहणं? किमपि तत्र नियामकं भवेत् खलु इत्युक्ते लिखति अन्यथा। नाम यदि अयं निषेधः नाज्झलौ इति निषेधः न स्यात् तर्हि किं भवेत्? अन्यथा दीर्घादीनामिव हकारादीनामपि ग्रहणकशास्त्रबलाद् अच्त्वं स्यात्। किं भवेत्? दीर्घादीनामिव यथा दीर्घादयः गृह्यन्ते सवर्णत्वेन। इदानीम् अकारः अस्माभिः ह्रस्वः उच्चारितः, सामान्यतः अ इति उच्चारितं। तर्हि अकारः किं करोति? ग्रहणकशास्त्रबलात् स्वसवर्णान् गृह्णाति। तेन अष्टादशानामपि ग्रहणं भवति। अष्टादशानाम् इत्युक्ते अकारस्य 18 भेदाः अस्माभिः उक्ताः किल। नाम आदौ ह्रस्वदीर्घप्लुत इति भेदाः, त्रयः भेदाः, ततः उदात्त अनुदात्तस्वरित इति भेदाः, पुनश्च अनुनासिक अननुनासिक इति कृत्वा 3 into 3 9, 9 into 2 18। तर्हि किं जातम्? 18 भेदानां ग्रहणं दीर्घादीनां यथा भवति, यथा प्राप्नोति, तद्वत् हकारादीनामपि ग्रहणकशास्त्रबलात् अच्त्वं स्यात् इति आपाद्यते। एवं ऋ इत्येव सुमति तत्र दधीष इत्यत्र ऋकारः गृह्यते चेत् यणादेशः स्यात् इति तथा आपाद्यते। तर्हि दीर्घादीनां ग्रहणं यथा भवति तद्वत् हकारादीनामपि अच्त्वं नाम तत्तस्थानिकत्वम् आरोप्य अच्त्वं स्यात्। नाम सर्वेपि तत्र अच् प्रत्याहारे एव अन्तर्भवन्ति। कुतः? तत्र अकारः वर्तते, इकारः वर्तते, ऋकारः वर्तते, लुकारश्च वर्तते। एते सर्वेपि तत्रैव अचि एव अन्तर्भवन्ति इति अच्त्वम् एतेषां स्यात्। अचि सति यणादिकम् इति आदिशब्देन सवर्णदीर्घः ग्राह्यः। सवर्णदीर्घः एकत्र प्राप्नोति यत्र प्रदर्शितं हरि दधि शीतलम् इत्यत्र। तर्हि ग्रहणकशास्त्रबलादच्त्वं स्यात् इति उच्यते। 18 भेदाः भवन्ति इति उक्तं, साधु सत्यं मन्यामहे। परन्तु 18 ग्रहणं कथं भवति? अकारे इति उच्चारिते नाम ह्रस्वः उच्चारितः, तर्हि तथापि दीर्घप्लुतादीनामपि अनन्तरं तेषां ये अवान्तरभेदाः सन्ति सर्वेषामपि ग्रहणं कथं स्यात्? प्रश्नः भवति किल। तर्हि ग्रहणकशास्त्रं किं? ग्रहणकशास्त्रबलाद् अच्त्वं भवति इत्युक्ते ग्रहणकशास्त्रं किं? तत्र किं नाम ग्रहणकशास्त्रम् इत्युक्ते गृह्णन्ति येन अकारादयः स्वसवर्णान् इति ग्रहणकम् इति भवति। तत्र ल्युट् प्रत्ययः आदौ विधीयते, इदानीं पश्यन्तु, प्रायः दृश्यते वा? इदानीं दृश्यते वा? गृह्णन्ति येन अकारादयः स्वसवर्णान् तद्ग्रहणकम् इति। करणे ल्युट् ततः स्वार्थे क। इदानीं प्रायः दृश्यमानमस्ति इति मन्ये। अस्मिन् पर्याये भवद्भिः दृष्टं स्यात् स्क्रीन्। दृष्टं किल? एवम् अतः
तत्र तर्हि इदानीं तत्र स्क्रीन् शेर् कर्तुं शक्यते। पूर्वतनम् एकवारं पश्यन्तु। आसहितः अच् आच् शाकपार्थिवादिसमासः आच् हल् च आज्झलो नाज्झलो इत्यादिकम्। अनन्तरं गृह्णन्ति येन अकारादयः स्वसवर्णान् तद्ग्रहणकं भवति। अनन्तरं करणे ल्युट् तेन ग्रहणक ग्रहण इति आगच्छति, ग्रहणम् इति। ततः ग्रहणशब्दात् पुनः स्वार्थे कप्रत्यय विधीयते चेत् ग्रहणकम् इति रूपं निष्पद्यते। एवं तर्हि किं तद् ग्रहणकशास्त्रम्? इदानीं तत्र केनचित् प्रश्नः कृतः, ग्रहणकशास्त्रं परं वर्तते, कथं तेन गृह्यते इत्युक्ते कश्चन वाक्यापरिसमाप्तिन्यायः इति वर्तते। तेनैव समुदितस्य बोधः भवति इति कथयामि, आगमिष्यति तदपि प्रसङ्गे, यत्रैव क्रमेण आगमिष्यति। इदानीं तावत् तत् पश्यन्तु। प्रश्नः भवतां कः स्यात्? प्रथमं तु दीर्घादीनामिव हकारादीनामपि ग्रहणकशास्त्रबलात् अच्त्वं स्यात् इति। तर्हि ग्रहणकशास्त्रबलात् अच्त्वं स्यात्, तर्हि किं तद् ग्रहणकशास्त्रम् इत्युक्ते लिखति तथा हि इति। नाज्झलो इति अवगतं किल सम्पूर्णं? तर्हि अग्रे प्रवर्तयामि। एवं नाज्झलोतः अग्रे गन्तुं शक्यते इदानीम्। ओके, तत्र पुनः कश्चन प्रश्नः भवतां, कः प्रश्नः इति। कः प्रश्नः? उदाहरणे तु रसोवर्णः आदौ परं सूत्रमस्ति। उदाहरणे तु रस्ववर्णः आदौ परं सूत्रे आकारः अस्ति कथमिति। आकारः कुत्र? सूत्रे आकारः वा? नाम नाज्झलो इत्यत्र वा? नाज्झलो इत्यत्र आकारः आसहितः अच् इति आकारस्य प्रश्लेषे किं मानम् इति तत्र वर्तते। तत्र आकारप्रश्लेषो अपि अत्र वर्तते। तेन विश्वपाभिः इत्यत्र होडः इति ढत्वं न भवति इति अग्रे आगमिष्यति। अतः सः अंशः मया तत्रैव त्यक्तः। भवतां तत्र अयं प्रश्नः भवति खलु, अत्र आ इति किमर्थं वक्तव्यं? न अज्झलो अज्झलो इति वक्तुं शक्यते। आकारः किमर्थं तत्र इति स्वतः अस्य प्रश्नस्य समाधानं कौमुदीकारः अग्रे कथयिष्यति। नाम अत्र आकारस्यापि प्रश्लेषः वर्तते नाज्झलो इति सूत्रे। अत एव तत्र विश्वपाभिः इत्यत्र होडः इति ढत्वं न भवति। तस्मिन्नेव प्रसङ्गे वाक्यापरिसमाप्तिन्यायमपि कथयिष्यामि। एवं तथैव किल, आकारः कुत्र इति आगच्छति, स्वतः आगच्छति। तत्र तमंशं न त्यजामः, तत्र मूले एव वर्तते। एकोऽपि अंशः नैव त्यज्यते। तर्हि इदानीं नाज्झलो इति एतावता यदागतं तद् ज्ञातं। तत्र आकारप्रश्लेषे कालसमयवेलासूत्रम् इति एकं सूत्रमस्ति, तत् प्रमाणं भवति। कथं तदपि सर्वं प्रतिपादयिष्यामि, प्रक्रियया एव प्रदर्शयामि। इदानीं तावत् ग्रहणकशास्त्रं नाम किम् इति ज्ञातव्यं। तर्हि तत् किं ग्रहणकशास्त्रं? येन अकारादयः स्वसवर्णान् गृह्णन्ति। एवं तर्हि तत् सूत्रं भवति, तत् शास्त्रं भवति अणुदित्सवर्णस्य च अप्रत्ययः इति। अणुदित्सवर्णस्य च प्रत्ययः इति। अणुदित् इति, अण्च उदिच्च अणुदित् सवर्णस्य च अप्रत्ययः इति। तर्हि अप्रत्ययः इत्यत्र प्रत्ययशब्देन किम् उच्यते? प्रत्ययशब्देन किं तत्र अण् इत्यादि प्रत्ययानां ग्रहणं वा इत्युक्ते न तथा। प्रत्ययशब्देन किं ग्राह्यम् इत्युक्ते आदौ तदेव लिखति। प्रतीयते विधीयते इति प्रत्ययः। प्रतीयते विधीयते इति प्रत्ययः। अविधीयमानः अण् उदिच्य सवर्णान् गृह्णाति इति अत्र लिखितम्। तर्हि प्रतीयते विधीयते इति प्रत्ययः। तर्हि विधीयमानः अत्र प्रत्ययशब्देन उच्यते, यस्य विधानं क्रियते।
अप्रत्ययः इति वर्तते खलु, तर्हि अविधीयमानः इति। यस्तु विधीयमानः भवति सः सवर्णान् न गृह्णाति। इत्युक्ते किं तस्य फलम् इत्युक्ते इदम ईश्, इदमः ईश् इति, इदमः इश् इति तत्र सूत्रमेकमस्ति। इदं शब्दस्य इश् इति आदेशः विधीयते। इदमः इश् एकं सूत्रमस्ति। तर्हि इदं शब्दस्य इश् इति आदेशः शित्वान् सर्वादेशः भवति। तर्हि इदम् इत्यत्र पश्यन्तु, इकारस्य एका मात्रा, द इत्यस्य अर्धमात्रा, तत्र अकारः तस्य एका मात्रा, पुनः मकारः वर्तते इदं शब्दस्य मु इति, तत्र अर्धा मात्रा इति आहत्य त्रिमात्रा भवति। इदं शब्दे त्रिमात्रा भवति। तर्हि त्रिमात्रिकस्य स्थाने इदानीं यः आदेशः कर्तव्यः इश् इति आदेशः, तत्र यः इकारः भवति, शकारस्तु इत् वर्तते, तर्हि तत्र यः इ इति वर्तते सः विधीयमानः वर्तते। तर्हि यदि सः सवर्णानां ग्राहकः स्यात् तर्हि त्रिमात्रिकस्य स्थाने, त्रिमात्रिकशब्दस्य स्थाने जायमानः इदानीं यः आदेशः सः त्रिमात्रिकः एव स्यात् इत्युच्यते। एवं किल? तर्हि सः न भवति, अत एव अप्रत्ययः इत्युक्तं। तर्हि अविधीयमानः, विधीयमानः सवर्णान् न गृह्णाति, अविधीयमानः गृह्णाति। अनन्तरं नाम अविधीयमानः कीदृशः? अण्। अविधीयमानः अण् सवर्णान् गृह्णाति, विधीयमानः न गृह्णाति। अनन्तरम् उदित् च, उदितपि सवर्णान् गृह्णाति। तर्हि उदितपि सवर्णान् गृह्णाति इत्युक्ते उदित् इत्यत्र अविधीयमानः इति अंशः न युज्यते। यतोहि उदित् तु विधीयमानोऽपि स्वसवर्णान् गृह्णात्येव। कथम्? इदानीं कुहोश्चु इत्यनेन कवर्गस्य स्थाने चवर्गः, कुतः? उदित्करणसामर्थ्यं। तत्र कु चु टु तु पु एते उदितः इति उच्यन्ते। कु चु टु तु पु एते उदितः इति उच्यन्ते किल? तर्हि कु इत्यनेन कवर्गः सर्वोऽपि गृह्यते, तर्हि तस्य स्थाने विधीयमानः च वर्गोऽपि सम्पूर्णः भवति। तर्हि सर्वेषां सवर्णानां तत्र ग्रहणं भवति। अत एव जगाद इत्यादिषु कुहोश्चु इति क्रियते किल? तर्हि जगाद इत्यत्र किमस्ति? गदधातुः गकारः वर्तते। तर्हि कु इत्यत्रापि यदि अविधीयमानः एव गृह्णाति इत्युक्ते अत्र विधीयमानः अस्ति, तर्हि ककारेण, ककारस्य स्थाने चकारः भवितुमर्हति। सम्पूर्णः नाम तस्य ग्रहणं न स्यात् स्वसवर्णानां। तर्हि कवर्गस्य सम्पूर्णस्य एव स्थाने खलु चवर्गः भवति। तर्हि क्रमेण तत्र भवति इति हेतोः जगाद इत्यादिषु उदित् करणसामर्थ्यात् विधीयमानोऽपि तत्र सवर्णान् गृह्णाति इति एवं वर्तते। तर्हि अविधीयमान नाम अप्रत्यय इति अंशः वर्तते। अविधीयमान इति तस्य सम्बन्धः केवलम् अण् इत्यनेनैव वर्तते, न तु उदित् इत्यनेन। अवगतम्? तर्हि प्रतीयते विधीयते इति प्रत्ययः अविधीयमानः अण् उदित् च सवर्णान् गृह्णाति। अविधीयमानः अण् सवर्णान् गृह्णाति, उदित् च सवर्णान् गृह्णाति इति। तर्हि अत्र अण् इति शब्देन किं ग्राह्यम्? अण् इत्युक्ते कः? नाम अण् अत्र परेण नकारेण भवति। हयवरट् लण् इति तत्र परनकारः वर्तते किल? तावत्पर्यन्तं तत्र परेण नकारेण अण् गृह्यते इति। किमर्थं तथा उक्तं परेण नकारेण इति? यतोहि अयुण् इत्यत्रापि नकारः वर्तते, पुनः हयवरट् लण् इति नकारः तत्रापि अस्ति, परन्तु अस्मिन् सूत्रे अण् इति परेण नकारेण गृह्यते। तेन यवलानामपि तत्र अनुनासिकादिभेदाः ये सन्ति तेषामपि ग्रहणं भवति। अन्यथा सामान्यतया अजुदित् सवर्णस्य च प्रत्ययः इत्येव वक्तुं शक्यमासीत्। अणुदित् इत्यपेक्षया अजुदित् इति कथनेनापि पर्याप्तमासीत्, परन्तु यवलाः अपि अनुनासिक अननुनासिक भेदेन द्विधा भवन्ति। संयन्ता इत्यादिषु तेषाम् उपयोगः आगमिष्यति, अग्रे उपयोगः वर्तते। अतः यवलानामपि तत्र ग्रहणं कर्तव्यं। यवल इति एते त्रयः अपि
अनुनासिकाः निरनुनासिकाश्च वर्तन्ते तेषामपि ग्रहणं यथा तेपि सवर्णान् यथा ग्रह्णीयुः तदर्थम् अत्र अणुदित् इति सूत्रे पठितम् अन्यथा अजुदित् सवर्णस्य इति कथनेन कार्यं साधयितुं शक्यमासीत् एवं तर्हि अत्र परेण नकारेण अण् भवति इति उदिच्च इत्यत्र कः अभिप्रायः इत्युक्ते अविधीयमानः अण् इति अस्ति किल उदित् च चकारसमुच्चयार्थः अविधीयमानः अण् सवर्णान् गृह्णाति उदित् अपि सवर्णान् गृह्णाति इति चकारसमुच्चयार्थः वर्तते एवम् अनन्तरम् उदितः इत्युक्ते अण् विषये उक्तम् अण् परेण नकारेण गृह्यते सूत्रे तर्हि उदित् इत्यंशेन केषां ग्रहणम् इत्युक्ते पु चु टु तु पु एते उदितः इति एते उदितः तर्हि एतावता किम् आयातम् अप्रत्यय इत्यनेन अविधीयमानः इत्युच्यते स च अविधीयमानः अंशः अण् इत्यनेनैव युज्यते तेन अविधीयमानः अण् सवर्णान् गृह्णाति विधीयमानः अण् सवर्णान् न गृह्णाति ते तस्य फलम् इदम ईश् इत्यत्र इदं शब्दस्य स्थाने त्रिमात्रिकस्य इदं शब्दस्य स्थाने जायमानः इश् इति आदेशः तत्र इकारः ह्रस्व एव भवति सः सवर्णान् यदि गृह्णीयात् तर्हि त्रिमात्रिकः प्लुतः भवति किल आदेशः तर्हि तादृशः न भवति त्रिमात्रिकः इकारः तत्र आदेशत्वेन न जायते अपि तु इकारः ह्रस्व एव तत्र आदेशत्वेन भवति एवं तस्य फलं तत् अनन्तरम् उदित्करणसामर्थ्यात् अविधीयमानः इति अंशः उदित् इत्यत्र न सम्बध्यते तस्य किं फलं जगाद इत्यादिषु कुहोश्चु इति कु इत्यनेन सर्वेषामपि ग्रहणं भवति सवर्णानां तर्हि चु इत्यत्रापि ये आदेशाः भवन्ति विधीयमाना एव सन्ति तथापि सर्वेषामपि ग्रहणं भवति इति अपरः अंशः तर्हि अण् इत्यनेन किम् इत्युक्ते अण् इत्यनेन तत्र परेण नकारेण सः ग्राह्यः अन्यथा अजुदित् इत्यनेन पर्याप्तमासीत् परन्तु अण् इति कथनेन यवलानामपि तत्र ग्रहणं भवति यवल इत्येते अनुनासिका अपि भवन्ति नाम सानुनासिकाः निरनुनासिकाश्च भवन्ति तेषामपि ग्रहणं यथा स्यात् तदर्थम् अणुदित् इति उक्तम् तर्हि आहत्य एतावता किं जातम् अ इति 18 अकाराः ये आसन् तर्हि अनेन शास्त्रेण अणुदित् सवर्णस्य च प्रत्ययः इति अनेन शास्त्रेण 18 ग्रहणम् इदानीं भवति अवगतं तदेव लिखति तदेवम् अ इति 18 संज्ञा तथा इकारो उकारौ अनन्तरम् इकारो उकारौ इत्युक्ते इकारश्च उकारश्च इकारो उकारौ तर्हि अ इत्यनेन 18 ग्रहणं भवति इकारेण उकारेणापि 18 तर्हि अकारः 18 विधः इत्युक्ते ह्रस्व अकारः उदात्तः अनुनासिक ह्रस्व अकारः उदात्तः अनुनासिकः तद्रीत्या गन्तव्यं तर्हि अ कीदृशः ह्रस्व उदात्त अनुनासिक ह्रस्व उदात्त अनुनासिक यथा अस्माभिः तत्र भेदः प्रदर्शितः तदनुगुणं भवद्भिः तत्र सुलभतया ज्ञातुं शक्यते एवमेव दीर्घविषये एवमेव प्लुतविषये तर्हि 18 संज्ञा अकारस्य नाम अत्र ग्रहणं भवेत् अनन्तरम् इकारस्य उकारस्य च ऋकारः 30 इत्युच्यते ऋकारः 30 ऋ इति वर्णेन तु 30 वर्णानां ग्रहणं भवति सवर्णानां कथं ऋलवर्णयोः मिदः सावर्ण्यं वाच्यम् इत्युक्तं तत्र ऋकारः 18 विधः भवति परन्तु लुकारस्तु 12 एव तस्य 12 एव भेदाः सन्ति इति पूर्वमेव प्रतिपादितं कुतः तस्य दीर्घाभावात् तस्य दीर्घरूपभेदः नास्ति इति हेतोः एवं तस्य दीर्घरूपभेदः नास्ति इति हेतोः तस्य 12 एव तर्हि आहत्य अस्य ऋकारस्य 30 भेदाः एवमेव लुकारोऽपि लुकारस्यापि तर्हि 30 भेदाः एवं तर्हि आहत्य कति सञ्जाता इति प्रश्ने सति झटिति केचन कथयेयुः 60 इति नास्ति 60 इति नास्ति तो ऋकारस्य सवर्णः यथा लुकारः लुकारस्यापि सवर्णः ऋकारः तर्हि अत्र 18 ग्रहणं प्लस् 12
तद्वत् तत्र द्वादशानां प्लस् अष्टादशानाम् इति 30 एव भेदाः आहत्य वर्तन्ते। षष्टि इति न वक्तव्यं। झट् इति यदि वयं पृच्छामः तर्हि 30 30 इति मिलित्वा कति इत्युक्ते अनालोच्य झट् इति केचन षष्टि इति कथयेयुः। एतादृश अनुभवः मम वर्तते। यत्र पाठितं तत्र कदाचित् एवमेव पृष्टं। ऋकारस्य 30 भेदाः, लुकारोऽपि तादृश एव। तर्हि 30 30 मिलित्वा षष्टि इति कैश्चित् उच्यते, तथा नैव। अनन्तरम् एचः द्वादशानाम् इति। एचः द्वादशानाम्। एचः इत्युक्ते ए ओ ऐ औ इति चत्वारः यद्वर्णाः भवन्ति तत्र द्वादशानाम् इति। अनन्तरं तत्र कुतः इत्युक्ते द्वादशानां नाम तत्र ह्रस्वरूपभेदः तेषां नास्ति इति। अनन्तरम् एदैतोः ओदौतोश्च नमितः सावर्ण्यम्। एदैतोः यथा ऋकारलकारयोस्तु अस्माभिः विशिष्य तत्र सावर्ण्यम् उक्तं, परन्तु एदैतोः ओदौतोश्च मिथः सावर्ण्यं नास्ति। तत्र द्वादशानां ग्रहणं कर्तव्यं तदेव तत्र भवति। किमर्थं तथा? एदैतोः ओदौतोश्च न मिथः सावर्ण्यम् इत्युक्ते अयौचिति सूत्रारम्भसामर्थ्यात्। यदि एकारेण ऐकारस्यापि ग्रहणं स्यात्, अनन्तरम् ओकारेण औकारस्यापि ग्रहणं स्यात्, तर्हि स्वतः यदा सवर्णग्राहकत्वं सिद्धं तथा सति किं नापादनीयमासीत् नाम किं न आरम्भणीयमासीत्? अयोच् इति सूत्रारम्भस्य अपेक्षैव नासीत् इति। अतः ए ओङ् अयौच् इति पृथक् सूत्रारम्भः दृश्यते इति हेतोः परस्परं तयोः सावर्ण्यं नास्ति। नाम एकारस्य ऐकारेण ओकारस्य औकारेण सावर्ण्यं परस्परं नास्ति। तेन ऐचश्चतुर्विंशतेः संज्ञा स्युः इति नापादनीयम्। तेन किं जातम् इत्युक्ते ऐचः चतुर्विंशतेः संज्ञा भवति इति नापादनीयम्। अवगतम्? एतत् स्पष्टमेव। अनन्तरं कथयति, इदानीं भवतां यः प्रश्नः आसीत् किल, नाम सावर्ण्यनिषेधः अत्र आकारस्यापि प्रश्लेषः दृश्यते इति। आकारः किमर्थम् आनीत इति कैश्चित् तत्र प्रश्नः कृतः आसीत्। सः अंशः इदानीम् उच्यते। नाम आसहितः अच् आच् आच्छहल् च आज्झलौ न आज्झलौ नाज्झलौ इति। एवं तत्र आकारः किमर्थः प्रश्लिष्टव्यः? किञ्च आकारस्य प्रश्लेषे मानमपि भवेत्। एवं तर्हि आकारस्य प्रश्लेषे मानमस्ति कालसमयवेलासु तुमुन् इति सूत्रम्। एवं तत्र कथयन्ति, तदेव मनसि निधाय। नाम आकारः प्रश्लिष्टः इत्यत्र किम् इत्युक्ते लिखन्ति, नाज्झलौ इति सावर्ण्यनिषेधः यद्यपि अक्षरसामाम्नायिकानामेव, तथापि हकारस्य आकारो न सवर्णः तत्र आकारस्यापि प्रश्लिष्टत्वात् इति। तेन विश्वपाभिः इत्यत्र होडः इति डत्वं न भवति इति वर्तते। कथम् इत्युक्ते अक्षरसमाम्नाये दीर्घादिभेदाः नैव पठिताः। तत् जागरूकतया भवद्भिः ज्ञातव्यम्। अस्माभिः सवर्णसंज्ञा निषेधः यदा आरब्धः, नाज्झलौ इति सूत्रं यदा आरब्धं, तदानीमपि किम् आपादितम्? अकार हकारयोः इकार शकारयोः ऋकार शकारयोः लकार सकारयोश्च मिथः सावर्णे प्राप्ते इत्यारब्धम्। तत्र आकार हकारयोः इति नारब्धम्। कुतः? अयं यः निषेधः वर्तते नाज्झलौ इति, सः अक्षरसामाम्नायिकानामेव। अक्षरसमाम्नाय शब्देन माहेश्वरसूत्राणि उच्यन्ते। तर्हि अक्षरसमाम्नायिकाः इत्युक्ते अक्षरसमाम्नाये भवाः अक्षरसमाम्नायिका। बह्वचोऽन्तोदात्त ठञ् इति ठञ् प्रत्ययः भवति। तर्हि अक्षरसमाम्नायिकाः एते ये वर्णाः सन्ति तेषामेव निषेधः उक्तः। तर्हि तेषामेव निषेधः इत्युक्ते तत्र दीर्घादिग्रहणं तु नास्ति किल। अ इ ऊण इत्येव पठितम्। अ इ ऊण ऋलुक् इत्यादि रीत्या तत्र अ इ इति नास्ति। तर्हि यः निषेधः उच्यते नाज्झलौ इति सूत्रेण, सः निषेधः अकार हकारस्य भवितुमर्हति,
आकार हकारस्य तु भवितुं नार्हति कारणं किं यदा अण् इति प्रत्याहारः नाम अच् इति प्रत्याहारः अस्माभिः यदा निर्मीयते तस्याम् अवस्थायां नाज्झलौ इति सूत्रं नारब्धमासीत् यतोहि सवर्णसंज्ञाविधायकं सूत्रं तुल्यास्य प्रयत्नं सवर्णम् इति यत् सूत्रमस्ति तस्य संख्यां भवन्तः पश्यन्तु तुल्यास्य प्रयत्नं सवर्णम् इति प्रायः तत्र किं नाम 119 इति भवति तुल्यास्य प्रयत्नं सवर्णम् इति 119 भवति अनन्तरं नाज्झलौ इति सूत्रं भवति 1110 अनन्तरं सवर्णग्राहकं सूत्रं यदस्ति अणुदित् सूत्रमिति एतत् बहु अग्रे वर्तते 1169 नाम यद्वारा सवर्णानां ग्रहणं भवति भवद्भिः एवं वक्तुं शक्यते अकारेण आकारोऽपि गृह्यते तर्हि अकारस्य यदा हकारेण निषेधः उक्तः तर्हि आकारस्यापि उक्त एव इत्युक्ते तथा नास्ति सवर्णग्राहकत्वं कदा सिद्ध्यति 1169 अणुदित् सवर्णस्य इति तदा तस्य निष्पत्तिः जाता अनन्तरं तर्हि अत्र आकारस्य तत्र नाम यदा तत्र अस्माभिः प्रत्याहारः निष्पाद्यते तस्याम् अवस्थायां तु दीर्घस्य ग्रहणं नासीत् तर्हि दीर्घस्य ग्रहणं नासीत् इति हेतोः तस्य आकारस्य हकारेण साकं निषेधः नैव स्यात् नैव प्राप्नुयात् अतः आकारोऽपि तत्र नाज्झलौ इति सूत्रे प्रश्लिष्टः इति तर्हि आकारप्रश्लेषे मानं किमपि भवेत् किल आकारप्रश्लेषे किं मानं भवेत् इत्युक्ते कालसमयवेलासु तून् इत्यत्र कालसमयवेलासु इति यद्वर्तते निर्देशः यः वर्तते वेलासु इति सः निर्देशः अत्र आकारप्रश्लेषे मानं भवति एवं कथम् इत्युक्ते वेला इत्यत्र लकारात् परत्वेन आकारः अस्ति वेलासु इति तर्हि प्रक्रिया माध्यमेन एव किञ्चित् प्रदर्शयामि भवतां कृते स्क्रीन् द्वारा किञ्चित् स्पष्टं भविष्यति काल समय वेलासु मून् इति सूत्रम् अस्मिन् सूत्रे अत्र पश्यन्तु सु इति सप्तमी वर्तते किल अत्र अस्माकं विचारः तत्र कालसमय वेलासु इत्यत्र विचारः यदि आकारस्य हकारस्य च सवर्णः स्यात् अस्मिन् अंशे अस्माभिः द्रष्टव्यम् अत्र वेलासु इत्यत्र कथमस्ति पश्यन्तु आ सु इति सुप् इति प्रत्याहार सुप् इति प्रत्ययः भवति सप्तमी बहुवचनमिति यदि अयम् आकारः हकारेण सवर्णः भवति इति मन्यताम् आकारः हकारेण सवर्णः इति मन्यताम् तर्हि किं स्यात् सुप् इति वर्तते किल तर्हि अस्य स्वादिष्वसर्वनाम स्थाने इति स्वादिष्वसर्वनाम स्थानेषु इति तत्र पदसंज्ञा भवति इति सूत्रेण स्वादिष्वसर्वनाम स्थानेषु अनेन पदसंज्ञा भवति एतत् नाम सु इति परे एतस्य पदत्वम् अस्ति एतत् इदानीं लघु कुर्मः एतस्य अस्माकं कार्यम् अत्र वर्तते अत्रैव कार्यं प्रवर्तनीयं तर्हि स्वादिष्वसर्वनाम स्थानेषु इति अत्र अयं यदि आकारः आकारत्वेन गृहीतः भवति तर्हि किम् अत्र संयोग नाम पदत्वम् अस्ति किल तर्हि संयोगान्तं यत् पदं तदन्तस्य लोपः स्यात् इति लोपः स्यात् आकारस्य एकम् एवं तदपि आपादयितुं शक्यते
किञ्च तत् किमर्थम् आपादनीयम् इत्युक्ते तत्र होडः इति ढत्वं स्यात् इति आपत्तिः प्रथमं प्रदर्शिता। इत्युक्ते होडः इति सूत्रं हकारस्य स्थाने ढकारः स्यात्। तत्र आपत्तिः का इत्युक्ते होढः इति एकं सूत्रमस्ति। हकारस्य स्थाने ढकारः भवति झलि पदान्ते। तर्हि पदान्ते अयं यः आकारः भवति अयम् आकारः हकारसदृशः इदानीं सवर्णत्वेन वर्तते इति हेतोः आकारेण यदि हकारस्य ग्रहणं स्यात् तर्हि होडः इति सूत्रेण आकारस्य स्थाने ढकारः स्यात् इति एकः क्लेशः। अनन्तरं ढत्वं तावत् इदानीम् असिद्धः इति मन्यते इति मन्यताम्। तर्हि किं स्यात् अयं यः हकारः इदानीं हकारः अन्ते वर्तते किल लकार आकारः तर्हि आकारः इदानीम् आकारत्वेन न गृह्यते सवर्णतया हकारेण गृह्यते चेत् अयमपि हकारः एवमस्ति। तर्हि अनयोः द्वयमपि संयुक्तः वर्णौ वर्तेते इति हेतोः संयोगः वर्तते। तर्हि संयोगान्तं यत् पदं तदन्तस्य लोपस्यात् इति हकारः लुप्येत। एवं तर्हि हकारः लुप्येत इत्युक्ते कालसमयवेलासु तून् इति सूत्रं पाणिनिना निर्दिष्टं। तर्हि कथं कालसमयवेल्सु इति। अनन्तरम् अन्यच्च लकारः कुत्र अन्तर्भवति इदानीं संयोगान्तं यत् पदं तत्तु असिद्धं किल अन्यथा अत्र शप्तमपि प्राप्नोति आदेशप्रत्ययः तत् न भवति। कुतः इत्युक्ते संयोगान्तलोपस्य असिद्धत्वात्। तर्हि कालसमयवेल्सु इति अनिष्टं नाम किमपि सम्पद्येत। अवगतं वा? इदानीं भवतां कृते अन्म्यूट् करोमि एकवारम्। आम् अवगतं किल नाम पाणिनिना निर्देशः कथं कृतः कालसमयवेलासु यदि आकारस्य हकारस्य च सवर्णसंज्ञा स्यात् तर्हि आकारः कथं ज्ञायते हकारः वर्तते इति वत् ज्ञायेत। तर्हि हकारः अस्ति इति वत् ज्ञायते तर्हि नाम तथा बुद्धिः भवति अस्माकं। तर्हि तत्र स्वादिषु सर्वनामस्थानेषु इति पदसंज्ञा यदा विधीयते प्रत्यये परे तर्हि आदौ तु होडः इति ढत्वं स्यात् कदाचित् तदेकः अंशः नाम होडः इति ढकारः स्यात् झलिपदान्ते अस्य ढः स्यात्। परन्तु अस्य असिद्धत्वात् यदि ढत्वं न भवति इति उच्यते तर्हि अयं यः हकारत्वेन दृश्यमानः आकारः अस्ति तस्य संयोगान्तलोपस्तु भवत्येव। संयोगान्तस्य लोपः इति सूत्रमस्ति। संयोगान्तस्य लोपः नाम संयोगान्तं यत् पदं किं कालसमयवेला इति तत्र हकारः आकारः इति एवं तर्हि कालसमयवेला इति एतावत्पर्यन्तं यत् पदं संयोगान्तं यतोहि हल् द्वयम् अस्ति इति हेतोः संयोगसंज्ञा वर्तते अत्र। तर्हि संयोगान्तं यत् पदं तदन्तस्य लोपः तदन्तस्य नाम अन्त्यवर्णस्य लोपः भवति। तर्हि कालसमयवेला निर्देशः नोपपद्यते कालसमयवेल्सु इति अनिष्टं किमपि स्यात्। अवगतं किल एवं इदानीं म्यूट् करोमि। तर्हि किम् आयातम् एतावता आकारप्रश्लेषः कथं तत्र सूत्रे आगतः तदेकं ज्ञातं। तस्य अन्यत् फलं तत्र प्रदर्शितम् आकारस्य प्रश्लिष्टत्वात् आकारोऽपि तत्र प्रश्लिष्टः इति हेतोः विश्वपाभिः इत्यत्र होडः इति ढत्वं न भवति इति। तत्र विश्वपाभिः इत्यत्रापि एवमेव। तत्र पुनः पश्यन्तु विश्वपाभिः इत्यत्र कथमस्ति विश्वपा इस् इति वर्तते। एवं अत्रापि पकारात् परम् आकारः वर्तते। अस्य आकारस्य अत्रापि विश्वपा इत्युक्ते पु आ इत्येव वक्तव्यं किल। तर्हि अयं यदि आकारः वर्तते इति मन्यताम् तर्हि अत्रापि समाना आपत्तिः यथा कालसमयवेलासु इति भवति तद्वत् अत्र संयोगान्तलोपः स्यात् अथवा होडः इति ढत्वं स्यात् इति अत्र उक्तं। परन्तु होडः इति ढत्वम् असिद्धमस्ति इति हेतोः
संयोगान्तलोपः स्यात् इति वक्तव्यं। तर्हि विश्वपाभि इत्यपेक्षया हकारोऽपि लुप्यते। तर्हि विश्वप् विस् इति एतादृशं किमपि अनिष्टं रूपमत्र स्यादिति क्लेशः। अवगतम्? एवञ्च अत्र आकारोऽपि प्रश्लिष्टः इति हेतोः विश्वपाभि इत्यत्र होडः इति ढत्वं न भवति इति उक्तम्। एवम् एतावत्पर्यन्तम् अस्माभिः नाज्झलो इति सूत्रविषये ज्ञातम्। अनन्तरं द्वितीयः विषयः तत्र अणुदित् सवर्णस्य च प्रत्यय इत्यत्र मया उक्तं किल, अजुदित् इति कथनेनापि तात्पर्यं नाम तेनापि सिद्ध्यते स्म। किमर्थं तथा अणुदित् इति उक्तम् इत्युक्ते तत्र अजुदित् इति कथनापेक्षया अणुदित् इति कथनस्य फलं किं भवति, अनुनासिक अनुनासिक अननुनासिक भेदेन यवलाः यवल इति एते वर्णाः द्विधा भवन्ति। तेन अनुनासिकास्ते तेन अननुनासिकास्ते द्वयोर्द्वयोः संज्ञा इत्युक्त्वा य य इं व वु ल लु इति अनुनासिक निरनुनासिक इति भेदात् द्विधा द्विधा भवन्ति। तेषामपि ग्रहणं तत्र अण् इति प्रत्यय नाम अण् इति उच्यते चेत् भवति। तत्र हकारग्रहणे कविताजी पृष्टवती नाम हकारग्रहणे तत्र आदेशप्रत्ययो भवति वा इत्युक्ते तत्र आदेशप्रत्ययो कुतो न भवति नाम इण् प्रत्याहारे यदि तदन्तर्भवति इति मन्यते लकारः, यदा तत्र संयोगान्तलोपः भवति चेदपि परन्तु संयोगान्तलोपः असिद्धः इति हेतोः न भवति इति वक्तव्यम्। एवं संयोगान्तलोपः न भवति इति वक्तव्यम्। अनन्तरं हकारः हकारत् नाम हकारत्वेनैव गृह्यते इति प्रथमं यदा आपाद्यते तर्हि तस्मिन् सन्दर्भे आदेशप्रत्ययो इति वक्तुं शक्यते। परन्तु ततः प्रागेव एतानि सूत्राणि प्राप्नुवन्ति, पूर्वापर्यमपि द्रष्टव्यं। सापि आपत्तिः भवितुम् अर्हति। कोऽपि न्यायः अस्ति इति कथयामि, तत्रैव इदानीम् आगम्यते। किमर्थम् एतत् आरब्धम् इत्युक्ते इदानीं सवर्णसंज्ञा इत्युक्ते सर्वेषामपि प्राप्ता। 18 सवर्णसंज्ञा भवति, तत्सर्वम् आसीत्। परन्तु तत्र हल्वर्णानां तत्र निषेद्धव्या किल, तर्हि निषेधसमर्पकेण साकं नाम अपवादेन अपवादविषयं परित्यज्यैव तत्र अस्माभिः तत्र प्रवेष्टव्यं। कुत्र? उत्सर्गविषये ज्ञातव्यम्। अन्यथा आदौ उत्सर्गविषये सर्वम् उक्त्वा ततः परं तत्र कार्यं कृत्वा नाम इदमपि जातं ततः परं निषेधः कर्तव्यः। अतः तत्र कश्चन क्रमः भवति। प्रकल्प्य च अपवादविषयं ततः उत्सर्गः अभिनिवेशते। प्रकल्प्य नाम परित्यज्य इति। अपवादविषयं परित्यज्य उत्सर्गविषये अभिनिवेशन्ते नाम बुद्ध्यारूढाः भवन्ति। उत्सर्गस्य ये विषयाः सन्ति ते बुद्ध्यारूढाः कदा भवन्ति? अपवादविषयं परित्यज्य उत्सर्गविषयाः बुद्ध्यारूढाः भवन्ति इत्युच्यते। तर्हि अत्र प्रकृतेऽपि पश्यन्तु, तपरस्तत्कालस्य इति तुल्यास्य प्रयत्नं सवर्णम् इति सूत्रेण अचां हलाञ्च परस्परं सवर्णसंज्ञा प्राप्ता आसीत्। यद्यपि अकार हकार इत्यादिनां तत्र अपवादविषयः इत्युक्ते सः विषयः त्यक्तः। हकारस्य न प्राप्नोति अकारेण, अनन्तरं षकारस्य न प्राप्नोति इकारेण, ऋकारेण षकारस्य न प्राप्नोति, सकारस्य लुकारेण न प्राप्नोति इति एतत् सर्वम् अपवादविषयं त्यक्त्वा निषेधविषयं त्यक्त्वा अवशिष्टः यः अंशः भवति उत्सर्गविषये तत्र अस्माकं बुद्धिः प्रवर्तते। तर्हि सवर्णसंज्ञा केषां केषाम् इत्युक्ते अ इत्यनेन 18 न तु तत्र हकारोऽपि, अनन्तरम् इकारः अपि 18 न तु तत्र शकारोऽपि, अनन्तरम् उकारोऽपि उकारः 18 इत्येव भवति। अनन्तरं ऋकारस्तावत् 30 तत्र शकारः नान्तरभवति इति। एतादृशरीत्या तद्विषयं परित्यज्य भवति इति। तत्र कश्चन न्यायः एकः उच्यते, कथम् एतस्य समुदितस्य ग्रहणम् अस्माभिः ज्ञातव्यम् इति। कश्चन न्यायः कः? तत्र वाक्यापरिसमाप्तिन्यायः इत्युच्यते। तत्र वाक्यापरिसमाप्तिन्यायः इत्युक्ते आदौ वर्णसमाम्नाये अयुन् इत्यादि सूत्रैः अकारादयः उपदिष्टाः वर्णाः, अकारात् हल् पर्यन्तम् अल् इति सर्वेपि वर्णाः उपदिष्टाः। तर्हि वर्णानाम् उपदेशः आदौ,
उपदेशात् परं तदनन्तरं हलन्त्यमिति सूत्रेण इत्संज्ञा उपदेशोत्तरकाला इत्संज्ञा भवति। एतस्य तत्र नाज्झलौ इति सूत्रे भाष्ये एव वाक्यापरिसमाप्तिन्यायः आगच्छति। तस्य प्रसङ्गः अत्र बालमनोरमायामपि वर्तते, तदेव मया इदानीं किञ्चित् अनुद्यते, अत्र स्क्रीन् मध्येपि प्रदर्शयिष्यामि। वर्णानाम् आदौ उपदेशः नाम वर्णसमाम्नाये अयुन् इत्यादि वर्णाः 14 सूत्रैः अकारादयः उपदिष्टाः। ततः हलन्त्यमिति सूत्रेण तेषाम् इत्संज्ञा नाम अन्त्यानां हलाम् इत्संज्ञा उच्यते। इत्संज्ञायाः कथनात् परम् आदिरन्तेन सहेता इत्येतत् सूत्रेण अच् इक् अण् इण् इत्यादि संज्ञाः प्रत्याहार संज्ञाः उच्यन्ते, नाम प्रत्याहाराः ज्ञाता भवन्ति इति। ततः पश्चात् तुल्यस्य प्रयत्नं सवर्णम् इति सूत्रेण समानस्थानक प्रयत्नकानां वर्णानां परस्पर सवर्ण संज्ञा विहिता। तदुत्तरम् अनुदित सवर्णस्य च प्रत्ययः इति एतत् सूत्रेण क्वचित् नाम अकारादि वर्णैः 18 वर्णानां ग्रहणं भवति, क्वचित् 12 ग्रहणं भवति इति ज्ञायते इति प्रोक्तम् अनुदित सूत्रेण। एतेन सर्वेणापि समुदितेन किम् उच्यते वाक्य इति समुदितेन वाक्येन तत्तद् लक्ष्येषु सवर्णानां ग्रहणं भवति। नाम सवर्णग्राहकत्वं कथम् इति काचित् प्रक्रिया एका वर्तते। आदौ वर्णानाम् उपदेशः, वर्णानाम् उपदेशात् परं तेषाम् इत्संज्ञा, इत्संज्ञायाः परं प्रत्याहार संज्ञा, एवं प्रत्याहार ज्ञानानन्तरं तुल्यस्य प्रयत्नं सवर्णम् इत्यनेन सवर्ण संज्ञाम् उक्त्वा सवर्णग्राहकत्वम् अनुदित इति सूत्रेण वक्तव्यम्। एवं एतत् समुदितं वाक्यापरिसमाप्तिन्यायः उच्यते, परन्तु तन्मध्ये यदा सवर्ण संज्ञा उच्यते अनुदित इति सूत्रेण ग्रहणकशास्त्रेण यदा 18 नाम 18 क्वचित् 12 यत् ग्रहणं भवति तत्र मध्ये नाज्झलौ इति सूत्रमपि वक्तव्यम्। एवं तत्र तपरस्तत्कालस्य इति तदनन्तरम् आगच्छति, तत्र तत्कालानां ग्रहणमिति तत् भिन्नम्। इदानीं तत्र नाज्झलौ इति यदुच्यते अनन्तरं तत्र तुल्यस्य प्रयत्नं सवर्णम् इति यदुच्यते ततः परं सवर्णसंज्ञा एतेषां भवति इत्युक्त्वा झटिति नाज्झलौ इति प्रतिगन्तव्यम्। नाज्झलौ इत्यनेन अपवादभूता विषयाः नाम निषेधात्मकाः विषयाः निवार्यन्ते। तर्हि यद् अवशिष्टं तर्हि के अवशिष्टाः अज्वर्णाः केचन अवशिष्टाः, अनन्तरं यवल इति 3 अवशिष्टाः। एते एव सवर्णान् गृह्णन्ति। एवं तर्हि येषां निषेधः कृतः ते अस्माभिः व्यावर्त्यन्ते इति उक्तम्। एतस्य समुदितस्यैव सवर्णसंज्ञाग्राहकरूपेण वाक्यापरिसमाप्तिन्यायः इति भाष्ये उक्तमस्ति। अनेनैव क्रमेण सवर्णानां ग्राहकत्वं बोधकत्वं वक्तव्यं। तदिदानीं भवतां कृते एकवारं प्रदर्शयामि स्क्रीन् द्वारा। वाक्यापरिसमाप्तिन्यायः पश्यन्तु। वाक्यापरिसमाप्तिन्यायः इति वर्णसमाम्नाये अयुन् इत्यादिभिः 14 सूत्रैः अकारादयः वर्णाः उपदिष्टाः। तदनन्तरं हलन्त्यम् इति सूत्रेण उपदेशे अन्त्यानां हलाम् इत्संज्ञा विहिता। अनन्तरम् इत्संज्ञायाः परम् आदिरन्तेन सहेता इति सूत्रेण अच् इक् यण् इत्यादि प्रत्याहाराः ज्ञाताः। अतः तुल्यस्य प्रयत्नं सवर्णम् इति सूत्रेण समानस्थानप्रयत्नकानां नाम येषां स्थानं समानमस्ति प्रयत्नश्च समानः वर्तते तेषां समानस्थानप्रयत्नकानां वर्णानां परस्परं सवर्णसंज्ञा विहिता। एतदुत्तरं सवर्णसंज्ञायाः विधानात् परम् अनुदित सूत्रेण अकारादिभिः वर्णैः 18 क्वचित् 12 च ग्रहणं प्रोक्तम्। एतेन सर्वेण समुदितेन वाक्येन तत्तल्लक्ष्येषु सवर्णानां ग्रहणं भवति, परन्तु अनुदित सूत्रेण नाज्झलौ इति निषेधसहितस्यैव तुल्यस्य सूत्रेण सावर्ण्यविधिः विवक्षितः।
किमित्युक्ते इदानीं यदा तुल्यस्य सवर्णम् इत्यनेन सवर्णविधिम् उक्त्वा अणुदित् इति सवर्णग्राहकं यत् सूत्रमस्ति, यत् शास्त्रमस्ति, तेन सवर्णानां ग्रहणं यदुच्यते तत्र नाज्झलौ इति निषेधवाक्यार्थेन सहितमेव उच्यते सावर्ण्यविधिः विवक्षितः। कुतः इत्युक्ते यदा इदानीं मया तत्र उदाहरणम् एकम् उक्तमासीत् किल, नाम 10 छात्राणां कृते कश्चन विधिः उच्यते, नाम भवद्भिः एतत् कर्तव्यम्, अनन्तरं द्वयोः विषये तस्य निषेधः कर्तव्यः, नाम भवद्भ्याम् इदं न कर्तव्यं, तर्हि तद्द्वयं विहाय अवशिष्टौ 8 एव तत् कार्ये तत्र प्रसक्ताः भवन्ति। तद्वत् इदानीं तत्र अकारादीनां सर्वेषां सावर्ण्यम् उच्यते, तत्र अकारस्य हकारेणापि यदि सावर्ण्यं प्राप्तं तर्हि तद्विषयं परित्यज्य, नाम हकारेण साकम् अत्र अकारस्य सावर्ण्यं परस्परं नास्ति इत्यादिकम् उक्त्वा निषेधम् उक्त्वा अवशिष्टांशः यः भवति अकार इकार इत्यादि तैः केषां केषां सावर्ण्यं भवति इति उच्यते। एवञ्च अणुदित् सूत्रेण नाज्झलौ इति निषेधसहितस्यैव तुल्यास्य सूत्रेण, नाम तुल्यास्य प्रयत्नं सवर्णम् इति सूत्रेण सावर्ण्यविधिः विवक्षितः। तदेव उच्यते प्रकल्प्य च अपवादविषयं ततः उत्सर्गः अभिनिविशते, नाम प्रकल्प्य नाम परित्यज्य अभिनिविशते तस्य बुद्ध्यारूढः भवति इत्यर्थः। बुद्ध्यारूढः भवति इति अर्थः भवति। एवं प्रकल्प्य च अपवादविषयं ततः उत्सर्गः अभिनिविशते, नाम उत्सर्गः इदानीम् उत्सर्गतः किं भवति, अकारस्य हकारस्यापि अकार हकारयोः परस्परं सावर्ण्यं प्राप्तम् उत्सर्गतया सामान्यतया, परन्तु अपवादतया तत्र निषेधः उच्यते, नाम अकारस्य हकारेण नास्ति इति। एवञ्च अभिनिविशते नाम बुद्ध्यारूढः भवति इत्यर्थः। तर्हि किम् आयातम्, प्रकल्प्य च अपवादविषयम्, एतत् वाक्यं पश्यन्तु, अयं न्यायः यः वर्तते, प्रकल्प्य च अपवादविषयं, प्रकल्प्य नाम परित्यज्य, अपवादविषयम्, अपवादविषयं परित्यज्य उत्सर्गः बुद्ध्यारूढः भवति, नाम यत्र निषेधः वक्तव्यः तत्सर्वं त्यक्त्वैव उत्सर्गस्य कार्यं प्रवर्तनीयम् अस्माभिः इति एतादृशरीत्या तत्र समाहितं नाज्झलौ इति सूत्रे। अवगतं किल? तर्हि एतावता एते अंशाः ज्ञाताः। एकवारं सम्पूर्णस्य संग्रहं कथयामि। एवं यदद्य पाठितं कुतः अस्माभिः आरब्धं, तुल्यास्य प्रयत्नं सवर्णम् इति सूत्रेण सवर्णसंज्ञा उक्ता, तत्र स्थान अनन्तरं यत्न इति स्थानयत्नविवेकः ज्ञातः आसीत्। ततः परं ऋलिवर्णयोः मितः सावर्ण्यं वाच्यम् इति उक्त्वा, यतोहि तुल्यास्य प्रयत्नं सवर्णम् इति सूत्रेण तत्र ऋलवर्णयोः समानस्थानकत्वेपि समानप्रयत्नकत्वेपि समानस्थानकत्वाभावात् सावर्ण्यं न प्राप्नोति, सावर्ण्यम् उक्तं, परन्तु तथा सत्यपि अन्यत्र समानस्थानकप्रयत्नानां केषाञ्चित् अचां हलां च परस्परं सवर्णसंज्ञा प्राप्ता। यथा अकारस्य हकारेण, इकारस्य शकारेण, ऋकारस्य शकारेण, अनन्तरं लुकारस्य सकारेण च परस्परं सवर्णसंज्ञा प्राप्ता, प्राप्तायां सवर्णसंज्ञायां निषेधः आरब्धः नाज्झलौ इति। तत्र नाज्झलौ इत्युक्ते तत्र आकारसहितः अच् स च हल् च आज्झलौ मिथः सवर्णौ नस्तः इति वाक्यार्थः बोधितः। तत्र आसहितः अच् इति तत्र विग्रहः प्रदर्शितः। किमर्थः सः विग्रहः प्रदर्शनीयः इत्युक्ते तत्र आकारस्य प्रश्लेषः वर्तते, तस्य फलं तु उक्तमेव अग्रे। किमित्युक्ते आसहित, यद्यपि तत्र अच् हल् च अज्झलौ न अज्झलौ नाज्झलौ इति सूत्रं वक्तुं शक्यमासीत्, परन्तु आसहितः अच् आच् आच् च हल् च आज्झलौ न आज्झलौ नाज्झलौ इति सवर्णौ नस्तः इति उक्तम्। तदुक्त्वा एतत् सूत्रं यदा आरब्धं तस्य फलं वक्तव्यं किल।
तर्हि तस्य फलं कथं वक्तव्यं नाम कुत्र तस्य फलं निषेधस्य इत्युक्ते दधि इत्यस्य हरति शीतलं षष्ठं सान्द्रम् इत्येतेषु परेषु यणादिकं न भवति नाम दधि इति शब्दः वर्तते ततः परत्वे हरति इति अस्ति चेत् तत्र यणादेश इको यणचि इति यणादेश प्राप्नोति हकारस्य अच्त्वेन ग्रहणं भवति चेत् यतो हि अकारः भवति किल असवर्णः भवति अनन्तरं हरति शीतलं शीतलम् इत्यत्र शकारः यः वर्तते सः शकारः तालुस्थानिकः इकारोपि तथैव भवति इति हेतोः तत्र सवर्णदीर्घः प्राप्नोति तन्न भवति षष्ठं सान्द्रम् इत्यत्र पुनः यणादेशः प्राप्नोति तदपि न भवति इति नाज्झलो इति सूत्रस्य फलम् अस्माभिः प्रदर्शितम् तत् प्रदर्श्य किं जातम् अन्यथा यदि इदं सूत्रं नारभ्यते निषेधसूत्रं नारभ्यते तर्हि किं स्यात् ग्रहणकशास्त्रबलात् एतेषां हकारादीनां हकार शकार षकार सकार इत्येतेषाम् अच्त्वं स्यात् कदाचित् अच्त्वेन ग्रहणं स्यात् एवम् इति उक्तं तर्हि किं तद् ग्रहणकशास्त्रम् इति अणुदित् सवर्णस्य च प्रत्ययः इति सूत्रं ग्रहणकशास्त्रं नाम गृह्णन्ति येन अकारादयः स्वसवर्णान् नाम येन स्वसवर्णान् अकारादयः गृह्णन्ति तत् शास्त्रम् अणुदित् सवर्णस्य इति नाम इदानीम् अकारः स्वसवर्णान् दीर्घादीनां ग्रहणं यथा करोति तद्वत् हकारमपि गृह्णीयात् तस्यापि सवर्णसंज्ञा वर्तते तुल्यस्य इति सूत्रेण तर्हि सा निषेद्धव्या अतः निषेधसूत्रमिदम् आरब्धम् एवं तर्हि अणुदित् सवर्णस्य इत्यत्र प्रत्ययः इति शब्दः आगतः अप्रत्ययः इति न प्रत्ययः अप्रत्ययः तर्हि प्रत्ययशब्देन किम् उच्यते अणादिप्रत्ययः वा इत्युक्ते नैव प्रत्ययः इत्युक्ते विधीयमानः अत एव प्रतीयते विधीयते इति प्रत्ययः इति तत्र उक्तं नाम विधीयमानः तस्य सम्बन्धः अण् इत्यत्र वर्तते तर्हि अविधीयमानः अण् सवर्णान् गृह्णाति विधीयमानस्तु न गृह्णाति तर्हि अविधीयमानः अण् सवर्णान् गृह्णाति विधीयमानः न गृह्णाति इत्युक्ते तस्यापि फलं किमपि स्यात् तस्य फलम् इदम ईश् इत्यत्र यदा सर्वादेशः ईश् इति आदेशः इकारः भवति शित्वात् सर्वादेशः भवति सः इकारः त्रिमात्रिकः न भवति इदमिति शब्दे त्रिमात्रा वर्तते मात्रात्रयं तर्हि त्रिमात्रिकः इकारः न भवति आदेशत्वेन इकारः ह्रस्व एव जायते आदेशत्वेन अनन्तरम् उदित् इति ग्रहणं कृतं तर्हि उदित् नाम कुचुटु तुपु एते उदितः इति तर्हि उदित् इत्यत्र किम् अविधीयमान इत्यंशः संयुनक्ति वा इत्युक्ते नैव उदित्ग्रहणसामर्थ्य उदित्करणसामर्थ्यादेव तत्र अविधीयमानः इति अंशेन तत्र अन्वयः नास्ति तर्हि उदित् तु विधीयमानोऽपि सवर्णान् गृह्णाति अत एव कुहोश्चु इत्यादिषु कवर्गस्य सम्पूर्णस्य सवर्णाः चवर्गीयाः तत्र प्रवर्तन्ते नाम चु इत्यनेन चवर्गीयाः सर्वेपि सवर्णाः गृह्यन्ते कु इत्यनेन कवर्गीयाश्च गृह्यन्ते इत्येतादृशरीत्या तत्र अस्माभिः समाहितं तर्हि तावता किं जातम् अनेन ग्रहणकशास्त्रबलेन केषां नाम कैः वर्णैः कति कति सवर्णाः गृहीता इति तत्र तेन निर्दिष्टम् अ इति अष्टादशानां संज्ञा नाम अ इति उच्यते चेत् अष्टादशानां ग्रहणं भवति इकार उकारोऽपि तथैव इकारः उकारश्च तथैव अनन्तरं ऋकारः 30 संज्ञा भवति ऋवर्णयोः मिदः सावर्ण्यं वाच्यम् इति उक्तत्वात् अनन्तरं ऋकारोऽपि तादृश एव इत्युक्तं सावर्ण्यमस्ति इति हेतोः अनन्तरं तत्र एज् विषये अवशिष्टम् ए ओ ऐ औ इति तर्हि एच् एदैत् नाम ये वर्तन्ते तर्हि एचः द्वादशानामेव संज्ञा तेषां ह्रस्वः नास्ति इति हेतोः द्वादशानां संज्ञा इति तु उक्तं परन्तु एदैतोः मितस्सावर्ण्यं नास्ति कुतः नास्ति एदैतोः ओदौतोश्च मितस्सावर्ण्यं नास्ति कुतः अयोच् इति सूत्रारम्भसामर्थ्यात् तेन एचः 24 संज्ञा भवति 24 इत्यादीनां संज्ञा भवति इति न वक्तव्यं नापादनीयम् इत्युक्तं ततः आसहितः अच् आच् इति आकारः तत्र निर्दिष्टः प्रश्लिष्टः इति कथं ज्ञायते
कालसमयवेलासु तुमुन् इति निर्देशात् तत्र आकारस्य प्रश्लेषः अस्ति इति ज्ञायते। अन्यथा कालसमयवेलासु इति निर्देशः नोपपद्यते इति अस्माभिः प्रक्रियानुसारेण प्रदर्शितं। नाम आकारः हकारत्वेन उच्यते चेत् सुप्रत्ययपरे तस्य पदसंज्ञा वर्तते स्वादिष्वसर्वनामस्थानेषु इति। तथा सति पदसंज्ञा अस्ति चेत् पदान्ते सत्वात् होडः इति ढत्वम् आपाद्यते अथवा संयोगान्तस्य लोपः इति वक्तव्यं ढत्वस्य असिद्धत्वात्। तर्हि तस्यैव फलं प्रदर्शितं विश्वपाभिः। तत्र आकारोऽपि प्रश्लिष्टः, यतोहि अयं यः नाज्झलौ इति निषेधः वर्तते सः निषेधः केषां भवति? अक्षरसमाम्नायिकानामेव। अक्षरसमाम्नाये ये वर्णाः पठिताः तेषामेव। तर्हि तत्र दीर्घादयः नैव उपदिष्टाः। तर्हि अकारस्य हकारेण निषेधः स्यान्नाम आकारस्य तु निषेधः हकारेण न भवति। तर्हि कथं तत्र वक्तव्यम् इत्युक्ते आकारः तत्र प्रश्लिष्टः। अतः हेतोः तस्मादेव हेतोः तत्र आकारस्य प्रश्लेषः अस्ति इति कारणात् विश्वपाभिः इत्यत्र होडः इति ढत्वं न भवति इति फलं प्रदर्शितम्। यथा तत्र कालसमयवेलासु इत्यत्र निर्दिष्टं तद्वत् अस्माभिः प्रक्रियया सर्वं तत्र भवतां कृते प्रदर्शितमस्ति। अनन्तरम् अनुदित्सवर्णस्य च प्रत्यये इति सूत्रे किमर्थम् अण् इति ग्रहणं कर्तव्यं परेण नकारेण इति इत्युक्ते अजुदित् इत्यनेन वक्तुं शक्यमासीत् विधीयमानः अण् उदित्य सवर्णान् गृह्णाति इत्युक्ते अज्वर्णाः सर्वेपि आगताः। तर्हि अजुदित् इत्युच्यताम्। अनुदिति तावत्पर्यन्तम् अनुधावनं किमर्थम् इत्युक्ते परेण नकारेण अत्र सूत्रे यदा अण् गृह्यते तर्हि तस्य फलं किं भवति? यवलाः ये वर्णाः सन्ति ते निरनुनासिकाः सानुनासिकाश्च वर्तन्ते इति हेतोः तत्र द्वयोः संज्ञा उच्यते इति। तेन अननुनासिकास्ते यवलाः द्वयोः संज्ञा इति। तस्मात् अनुनासिक अननुनासिक भेदेन यवलाः द्विधा भवन्ति इति प्रतिपादितम्। इतः परं तपरस्तत्कालस्य इति सूत्रम् आगमिष्यति। तस्य विवरणं श्वः तत्र भवतां कृते प्रदास्यते। अद्य एतावता अस्माभिः यथा ग्रन्थं क्रमेण सर्वोपि विषयः भवतां कृते नाज्झलौ अनन्तरम् अनुदित्सवर्णस्य च प्रत्यये इति एतत् सूत्रद्वयसम्बद्धः विषयः यः वर्तते सर्वोपि प्रतिपादितः। धन्यवादाः।